ॐ श्रीगणेशाय नमः। अथ श्री रामाष्टोत्तरशतनाम स्तोत्रम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्येयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जमदग्निमहादर्प दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वे दण्डकारण्यपावनः अहिल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रीछवानरसन्धाते चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्राह्मण्यो मुनिसंस्तुतः महायोगे महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः आदिदेवो महादेवो महापुरुष एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः स्मितवक्त्रोमिताभासी पूर्वभासे च राघवः अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्येयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जमदग्निमहादर्प दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वे। दण्डकारण्यपावनः। अहिल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। रीछवानरसन्धाते चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्राह्मण्यो मुनिसंस्तुतः। महायोगे महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः। आदिदेवो महादेवो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मितवक्त्रोमिताभासी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पारः सर्वदेवात्मकः परः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः। वाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसल्येयः खरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः। जमदग्निमहादर्प दलनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजम्। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वे दण्डकारण्यपावनः। अहिल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। रीछवानरसन्धाते चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्राह्मण्यो मुनिसंस्तुतः। महायोगे महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः। आदिदेवो महादेवो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मितवक्त्रोमिताभासी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः सूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पारः सर्वदेवात्मकः परः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः। वाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसल्येयः खरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः। जमदग्निमहादर्प दलनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजम्। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वे दण्डकारण्यपावनः। अहिल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। रीछवानरसन्धाते चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्राह्मण्यो मुनिसंस्तुतः। महायोगे महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः। आदिदेवो महादेवो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मितवक्त्रोमिताभासी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः सूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पारः सर्वदेवात्मकः परः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः। वाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसल्येयः खरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः। जमदग्निमहादर्प। दलनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजम्। दूषणत्रिशिरो हन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वे दण्डकारण्यपावनः। अहिल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। रीछवानरसन्धाते चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्राह्मण्यो मुनिसंस्तुतः। महायोगे महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः। आदिदेवो महादेवो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मितवक्त्रो मिताभासी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पारः सर्वदेवात्मकः परः।